भगवते सर्वात्मिका त्रिगुणात्मिका ह्रीं बीजाधिष्ठात्रे श्री महालक्ष्मी प्रेयता degrees.
ఓం నమస్తండికాయే ఓం ఋషిరువాచ స్వాహా చండేతని హదే దైత్యే ముండే దివినిపాదే భూరే దుదరే నేనుషేరే సుదరే కరస్వాహా నకోపపరాధేన చేతా శుభక ప్రకృతే భద్రాజే నియతా ప్రణతా స్మతాం కాంగాజే సాయుధాజే దవాహనాజే పరివారాజే సర్వాలంకార భూజాజే స్త్రీ అష్టసిద్ధప్రదాయిని స్త్రీ మహాసరస్వతీ మహాభో సరస్వతీ ప్రియత దశమాధ్యాయ దేవతాజీ దశ విద్యా స్వరూపిణ్యే శ్రీ శ్రీ విద్యా స్వరూపిణ్యే శ్రీ చండికా పరమేశ్వర్యే శ్రీ మహాసరస్వత్యే నమః గంధపత్ర పుష్పాక్షత కుంకుమ బలతాంబూలదయితాం మహాహుతిం సమర్పయామి నమః స్వాహా.
नवदुर्गात्मिकां साक्षात् कन्याम् आवाहयाम्यहं कन्यता परमेश्वर्यै नमः कन्यका परमेश्वर्यै नमः ध्यायामि आवाहयामि ॐ सर्वमङ्गलमाङ्गल्ये द्वे दर्वार्थदादिके शरण्ये त्र्यम्बके देवे नारायणे नमोऽस्तुते ॐ महाकाल्ये नमः महाकालीं ध्यायामि महालक्ष्मी नमः महालक्ष्मीं ध्यायामि ॐ महासरस्वती नमः महासरस्वतीं ध्यायामि आवाहयामि भटुकबहिर्वाज नमः ॐ निघृष्वैरपुत्र आभरणगन्धवस्त्रपुष्पाक्षतैः सकल आराधनैस्तर्पितम् ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्गरेशिनीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियमर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्दुपुत्रका उतपुरन्नधृष्मर्चत समर्पयामि कुमारस्वामिने नमः शोभनार्थे अक्षतां समर्पयामि पुष्पमालां समर्पयामि कटुकभैरवाय नमः पुष्पमालां समर्पयामि पुष्पैः सम्पूजयामि धूपोजं प्रति गृह्यतां धूपमाघ्रापयामि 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 धूपार्घ्यमाचमर्पयामि पुष्पाणि समर्पयामि ब्राह्मे नमः ॐ माहेश्वर्ये नमः कौमार्ये नमः विष्णुव्ये नमः वाराह्ये नमः चामुण्डाय नमः ॐ असिताङ्गभैरवाय नमः रुरुभैरवाय नमः दण्डभैरवाय नमः
سبرمانيا كارونامورالي سمار فاياني رنجر بدر بستم لسوامي بكتلة بربلتلة نكبر مها سرسوتي نمها سبحام هم سمبرادة أم تتسد سكالا سوبهاج يا مهالكشمي نمها سبحام مها سرسوتي نمها سبحام هم سمبرادة أم تتسد يو بيبرد درستو دمستا سن مانغالا نسندو أم سرو مانغالا مانغال ديجوي سرو آرثاكاتي Bhavani Jaya Jaya Bhavana Gambya Jaya Jaishwar Jaya Namaha Om Yuvam Vastra Nive Basava Sadhe Yuvo Rachedra Mantavoha Sarga
أبادرتامدرتان بشفرتين بترا ورنا ستيثي ಶ್ರಯಂ ದಿವ್ಯ ಪರಿಮಳ ಗಂಧಾಂಧಾರಯಾಮಿ ಗಂಧಾನಾಮ ಪರಿಹರಿದ್ರ ಕುಂಕುಮ ಚೂರ್ಣಂ ಸಮರ್ಪಯಾಮಿ ಮಂಗಳ ದ್ರವ್ಯಾನಿ ಸಮರ್ಪಯಾಮಿ ಅಕ್ಷತಾಂ ಸಮರ್ಪಯಾಮಿ ಚಂಡಿಕಾ ಪರಮೇಶ್ವರ್ಯೈ ನಮಃ. परमेश्वर्यै नमः पुष्पमालां समर्पयामि पुष्पं वेदः पुष्पमां प्रजावान् दशमां भवति चन्द्रमावापां पुष्पं पुष्पमां प्रजावान् दशमां भवति चन्द्रिका परमेश्वर्यै नमः दिव्यमालां समर्पयामि पुष्पमालां समर्पयामि विष्णुमी आचमनीयं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्सुवः परम तत्तल भेर्गावो भवन्दुनः ॐ अमृते अमृतोद्भवे अमृतेश्वरे अमृतवर्षिणि अमृतं श्रावय श्रावय स्वाहा चण्डिका परमेश्वर्यै नमः अमृतं निवेदयामि समस्तोपचारान् समर्पयामि आर्द्रान् यत्करोति अमृतं श्रावय श्रावय स्वाहा अमृतं श्रावय श्रावय स्वाहा अमृतं श्रावय श्रावय स्वाहा अमृतं अधिनिष्ठेर्न सन्तोषधीः मधुनक्तमतोषसि मधुमत्त्वार्थिवगुं व्रजः समर्पयामि Thank you.
ಶಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯ ನಿಧಯರ್ಥಿನಾಂ ಶ್ರೀ ವೆಂಕಟ ನಿವಾಸಾಯ ಶ್ರೀನಿವಾಸಾಯ ಮಂಗಳಂ ಪರಿವಾರ ಶ್ರೀವರದ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿ ನಮಃ ಸರ್ವೋಪಚಾರ ಪೂಜಾರ್ಥೆ ಸರ್ವಮಂಗಳ ಪ್ರಾಪ್ತ್ಯರ್ಥೆ ಜಮಂಗಳ ನೀರಾಧನಂ ಸಂದರ್ಶಯಾಮಿ ರಕ್ಷರಕ್ಷಾಂ ಧಾರಯಾಮಿ ಆಚಮನೀಯಂ ತವ ಪ್ರಯಾಮಿ ಏಡುಬಂಡಲವಾಡ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಕಲಿಯುಗ ವರದ ವೆಂಕಟರಮಣ ಗೋವಿಂದ